दशाधिकशततमः सर्गः। इक्ष्वाको वंशकीर्तनं। क्रुद्धमाज्ञाय रामन्तो वसिष्ठः प्रत्युवाचः। जाबालरपि जानीते लोकस्यास्य गतागतिं। निर्वर्तयितु कामस्तु त्वामेतद्वाक्यमुक्तवान्। इमां लोकसमुत्पत्तिं लोकनाथ निबोध मे। सर्वं सलिलमेवासीत् पृथिवी यत्र निर्मिता। तत समभवद्ब्रह्मा स्वयंभूर्दैवतैः सह। स वराहस्ततो भूत्वा प्रोज्जहार वसुन्धरा। असृजच्छ जगत्सर्वं सह पुत्रैः कृतात्मभिः। आकाशप्रभवो ब्रह्मा शाश्वतो नित्य अव्ययः। तस्मान्मरीचिः संजज्ञे मरीचेः कश्यपः सुतः। विवस्वान् कश्यपाज्जज्ञे मनुर्वैवस्वतः सुतः। स तु प्रजापतिः पूर्वमिक्ष्वाकुस्तु मुनोः सुतः। यस्येयं प्रथमं दत्त्वा समृद्धा मनुनामहि। तमिक्ष्वाकमयोध्यायां राजानं विद्धिपूर्वकम्। इक्ष्वाकोऽस्तु सुतः श्रीमान् कुक्षिरित्येव विश्रुतः। कुक्षेरथात्मजो वीरो विकुक्षिरुपपद्यत। विकुक्षेरस्तु महातेजा बाणः पुत्रः प्रतापवान्। बाणस्य तु महाबाहुर् अनरण्यो महायशाः। नानावृष्टिर्बभूवास्मिन् दुर्भिक्षं सदाम्बरे। अनरण्ये महाराजे तस्करो नापि कश्चन। अनरण्यान् महाबाहुः पृथुराजा बभूवः। तस्मात् पृथोर्महाराजस्त्रिशङ्कुरुपपद्यत। स सत्यवचनाद्वीरः स शरीरो दिवङ्गतः। त्रिशङ्कोरभवत्सूनुर्दुन्धुमारो महायशाः। दुन्धुमारान् महातेजा युवनाश्वो व्यजायत। युवनाश्वसुतः श्रीमान् मान्धाता समपद्यत। मान्धातस्तु महातेजा सुसन्धिरुपपद्यत। सुसन्धेरपि पुत्रो द्वौ ध्रुवसन्धिः प्रसेनजित्। यशस्वी ध्रुवसन्धेस्तु भरतो रिपुसूदनः। भरतात्थो महाबाहुरसितो नाम जायत। यस्यैते प्रतिराजाना उतपद्यन्त शत्रवः। हायैयास्तालजङ्घाश्च शूराश्च शशिबिन्दवः। तांस्तु सर्वान् प्रतिव्यूह्य युद्धे राजा प्रवासितः। स च शैलवरे रम्ये बभूवाभिरतो मुनिः। द्वे चास्य भार्ये गर्भिण्यो बभूवरुतिरिश्रुतिः। एकगर्भविनाशाय सपत्न्यै गरलं ददौ। भार्गवच्यवनो नाम हिमवन्तमुपाश्रितः। तं ऋषिं समुपागम्य कालिन्दी त्वभ्यवादयत्। स तामभ्यवदविप्रो वरेप्सुं पुत्रजन्मनि। पुत्रस्ते भविता देवी महात्मा लोकविश्रुतः। धार्मिकश्च सुशीलश्च वंशकर्तारिसूदनः। कृत्वा प्रदक्षिणं सा तु मुनिं तमनुमान्य च। पद्मपत्रसमानक्षं पद्मगर्भसमप्रभं। ततः सा गृहमागम्य देवी पुत्रं व्यजायत। सपत्न्या तु गरस्तस्यै दत्तो गर्भजिघांसया। गरेण सह तेनैव जातः सगरोऽभवत्। स राजा सगरो नाम यः समुद्रमखानयत्। इष्ट्वा पर्वाणि वेगेन त्रासयन्तमिमाः प्रजाः। असमञ्जस्तु पुत्रोऽभूत् सगरस्येति न श्रुतम्। जीवन्नेव स पित्रा तु निरस्तः पापकर्मकृत्। अंशुमानिति पुत्रोऽभूदसमञ्जस्य वीर्यवान्। दिलीपोऽंशुमतः पुत्रो दिलीपस्य भगीरथः। भगीरथात् ककुत्स्थो ककुत्था येन विश्रुताः। ककुत्थस्य च पुत्रोऽभूत् रघुर्येन तु राघवाः। रघोस्तु पुत्रस्तेजस्वी प्रवृद्धः पुरुषादकः। कल्माषपादः सौदास इत्येवं प्रथितो भुवि। कल्माषपादपुत्रोऽभूच्छङ्खणस्त्विति विश्रुतः। यस्तु तद्वीर्यमासाद्य सहसैन्यो व्यनीनशत्। शङ्खणस्य च पुत्रोऽभूच्छूरः श्रीमान् सुदर्शनः। सुदर्शनस्याग्निवर्ण अग्निवर्णस्य शीघ्रगः। शीघ्रगस्य मरः पुत्रो मरोः पुत्रः प्रशुश्रुकः। प्रशुश्रुकस्य पुत्रोऽभूदम्बरीषो महाद्युतिः। अम्बरीषस्य पुत्रोऽभून्नहुषः सत्यविक्रमः। नहुषस्य च नाभागः पुत्रः परमधार्मिकः। अजश्च सुव्रतश्चैव नाभागस्य सुता बुभौ। अजस्य चैव धर्मात्मा राजा दशरथः सुतः। योजित्वा वसुधां कृत्स्नां दिवं शासति च प्रभुः। तस्य ज्येष्ठोऽसि दायादो राम इत्यभिविश्रुतः। तद्गृहाणस्वकं राज्यमवेक्ष्यस्व जननृप। इक्ष्वाकूणां हि सर्वेषां राजा भवति पूर्वजः। पूर्वजेनावरः पुत्रो ज्येष्ठो राज्येऽभिषिञ्चते।
स राघवाणां कुलधर्ममात्मनः सनातनं नाद्य विहन्तुमर्हसि प्रभूतरत्नामनुषाधिमेधिनी प्रभूतराष्ट्रां पितृवन्महायशः इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्याकाण्डे इक्ष्वाकुवंशकीर्तनं नाम दशाधिकशततमः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।